गणपतये नमः। ओं नमो भगवते रुद्राय रुद्रमन्यवभवामहाभवामिनी गजानस्तनुवागस्तमयादिगस्ताविजागतिः यामिनं गिरिरन्दहस्तेन पश्यस्तवे वाङ्गेरित्रदाङ्कुरवायुं ते पुरुषं जगते नवजतां स्वाङ्गिरिलां चावदामते धानस्तं रमिजगदयत्वं सुमना असते यमो नदति भक्तां प्रथमो दैव्यो विगते अधीतसंभान्यं नमो नीलग्रीवाय सहस्राक्षाय नीलभे नमस्ते अस्वायुधाय नातताय धृष्णवे उपाभ्यामुदधे नमो भावुभ्यान्तपतन्वने नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरा नमो नमो रुद्राय ददामिने क्षेत्राणां पदये नमो नमः सूर्याय हन्याय वनानां पदये नमो नमः ककुबाय निषङ्गे तेनानां पदये नमो नमो निषङ्गिनैर्दिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते साधूनां पदये नमो नमो निचेतारेभ्यस्तवो नमो नमः आगच्छभ्यो गतभ्यस्तवो नमोऽस्यभ्यो विद्यभ्यस्तवो नमो नमः आसेनेभ्यः शयानेभ्यस्तवो नमो स्वपस्भ्यो जाग्रद्भ्यस्तवो नमो नमः तिष्ठभ्यो दारुद्भ्यस्तवो नमो नमः सभापतिभ्यस्तवो नमो नमो हस्वेभ्यो नमो वृक्षेभ्यो वृषपतिभ्यस्तवो नमो नमो राधेभ्यो प्राजपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो मध्याच्छुल्लकेभ्यस्तवो नमो नमो रथिभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथभ्यो रथकारेपाय च रुद्राय नमः सर्वाय च पशुपतये नमो नीलग्रीवाय च श्रीकण्ठाय नमः कबन्दिने धनुर्धरेवाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च पृष्ठाय च नमो मेरुष्टभागतेषु मदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धते च नमो क्रियाय च प्रसवाय च नमः आतवेकाय